నారాయణీయం దశకం 37 సాంద్రానందతనోహరే ననుపురా దైవాసురే సంగరే త్వత్కృత్వా అపి కర్మశేషవసితో ఏతే నయాతా గతిం తేషాం భూతలజన్మనాం దితిభువాం భారేణ దూరార్తితా భూమి ప్రాప విరించమాశ్రితపదం దేవ్యై పురైవాగతైః हा हा दुर्जनभूरिभारमतिथां पाथो निधौ पातुकाम् एतां पालय हन्त मे विवसतां सम्पृच्य देवानिमान् इत्यादि प्रचुरप्रलापविवसाम् आलोक्य दाता महीं देवानां वदनानि वीक्ष्य परितो दद्यौ भवन्तं हरे ऊचे वचाम्बुजभूरमूनै सुराः सत्यं दरिद्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरा वयमितो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनं ते मुग्धानिलशालि दुग्धजलदे स्थिरं गता सङ्गताः यावत् त्वत्पदचिन्तनैकमनसस्तावत्सपातो जभूः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नोचिवान् आज्ञातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यतां जाने दीनदशामहं दिविषदां भूमे च भीमैर्नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्टिकुले भवन्तु कलया देवाङ्गनाच्छावनौ मत्सेवार्धमिति त्वदीयवचनं पातो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापिता स्वान्तेष्वीसगतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवतु सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहद् राजा ससूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन् एतौ सूततया गतः पतिरथे व्योमोत्थयाद्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्मीं कृपाणीमदातु गृह्णान चिकुरेषु तां खलमतिः सौरे चिरं स्वान्तनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाह्नन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनपसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराच्च यदवो जानासि किं न प्रभो मायावी स हरिर्भवत् पृथकृते भावी सुरप्रार्थनात् इत्याकर्ण्ययदूनदूधुनदसौ सौरे च सूनूनहन् प्राप्ते सप्तमगर्भता महीपतौ त्वत्प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशित विभो संस्तूयमानः सुरैः स त्वं कृष्ण विधूय रोगपटलीं భక్తిం పరాం దేహి మే. ఇక్కడ నారాయణ కలిగురు చెప్పకూడదు.